सार परमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। शृण्यधातोः लिटि रूपाणि परस्मैपदे यानि रूपाणि भवन्ति अस्माभिस्तानि दृष्टानि। अधुना आत्मनेपदे शृण्य लिट् तो लिटस्तझयो रेशिरेच इति एश् आदेशः श्री ए द्वित्वम् अभ्यासकार्याणि च शिश्रि ए अस्य असंयोगा लिट् कित् इति अस्यापि कित्वं भवति। तस्मात् गुणवृद्धि न भवतः इयङ् आदेशो भवेत्। आत्मनेपदेषु सर्वत्रापि इयङ् आदेशः भवेत्। शिश्रिये इति भवेत्। शिश्रिये, शिश्रियाते, शिश्रीरे, शिश्रियिषे इति तत्र इडागमः भवेत्। शिश्रियिषे, शिश्रियाथे, शिश्रियिध्वे, शिश्रियिध्वे इति भवेत्। शिश्रि तत्रापि इडागमः भवति। तत्र विकल्पेन मूर्धन्यादेशः स्यात्। शिश्रियिध्वे, शिश्रियिढ्वे उभयथापि भवितुमर्हति। अत्र शी श्री द्वे इति वर्तते। ध्वम् ध्वम् इत्यत्र तत्र टित आत्मनेपदानां टेरे इति एकारादेशो भवेत्। टेः एकारादेशः, तस्मात् शिश्रि द्वे इति भवेत्। आर्धधातुकस्येड्वलादेः इति इडागमः इद्ध्वे इति भवेत्। अधुना किं भवेत्? इयङ् अस्य कित्वात् गुणो न भवेत्, इयङ् आदेशः भवेत्। श्रिय इद्ध्वे इति स्यात्। अधुना किं स्यात्? अत्र इण् अन्तम् अङ्गं वर्तते। इण् अन्तम् अङ्गं यकारस्य इण्त्वात् यकारः अपि इण् प्रत्याहारे समायातो वर्तते। इणः परः इड् वर्तते। इट् इणः परः यः इट्, तस्मात् परः यः धकारः शीध्वं लुङ् लिटां धः, तस्य
मूर्धन्यादेशो भवेदिति सूत्रं वर्तते। किं सूत्रम्? न तत्त्वन्यत्, ततः अनन्तरं किञ्चिदन्यत् सूत्रं न तत्र इणशीध्वं लुङ्लिटां धोङ्गात् इत्यत्र तु विकल्पः नास्ति, तत्र विकल्पः नास्ति। ततः परम् अष्टाध्याय्यां तत्र न, अष्टाध्याय्याम् अन्यत् सूत्रं वर्तते। किम्? इटो वा इत्यस्ति खलु। इणः परः यः इट्, ततः परः यः शीध्वं लुङ्लिटां धकारः, तस्य विकल्पेन मूर्धन्यादेशो भवेत्। वा इत्यस्ति तत्र। अत्र इण् वर्तते, किन्तु इणः परः इड् अपि वर्तते, तस्माद् विकल्पेन मूर्धन्यादेशो भवेत्। तस्मात् रूपद्वयं स्यात्। भवद्भिः अष्टाध्यायी द्रष्टव्या। यदि अष्टाध्यायी दृश्यते तदैव अवगन्तुं शक्यते सूत्राणां प्रवृत्तिः कथं भवति इति। क्व वर्तते सूत्रम्? इणशीध्वं लुङ्लिटां धोङ्गात् इति सूत्रं को वर्तते? विभाषेटः। विभाषेटः विभाषेटः इति सूत्रं भवति। विभाषा इटः इति सूत्रं वर्तते। इणः परः यः इट्, तस्य तस्मात् इडः परः यः धकारः वर्तते शीध्वं लुङ्लिटां, तस्य अत्र इणशीध्वं लुङ्लिटां धोङ्गात् इत्यस्य सर्वस्याप्यनुवृत्तिर्भवति। अत्र एवं किम् अनुवर्तते इति दृश्यते चेत् सूत्राणाम् अवगमनं सुकरं भवति। विभाषेटः इति अत्र विकल्पः। किं संख्या 79। शिश्रियध्वे इति ढत्वपक्षे रूपं, ढत्व अभावपक्षे शिश्रियध्वे इति रूपं। शिश्रिये शिश्रियाते शिश्रियिरे, शिश्रियिषे शिश्रियाथे शिश्रियध्वे शिश्रियध्वे, शिश्रिये शिश्रीवहे शिश्रीमहे, तत्रापि इडागमः शिश्रियिवहे शिश्रियिमहे। अधुना लुट्, तत्रापि परस्मैपदम् आत्मनेपदम् उभावपि भवतः। नेपदपक्षे रूपाणि शयिता, शयितारौ शयितारः, शयितासि शयितास्थः शयितास्थ, शयितास्मिः शयितास्वः शयितास्मः इति स्यात्। इडागमः तत्र तास्, शतासील् ऋलुटोः इति तास्, तस्य वलाद्यार्धधातुकत्वात् इडागमः। तासि परे इकारस्य गुणः अपि भवेत्। सार्वधातुकार्धधातुकयोः इति श्रीधातोः इकारस्य गुणः, परम् अयादेशश्च शयिता इति भवेत्।
शयिता शयितारौ शयितारः शयितासि शयितास्थः शयितास्थः एवं रूपाणि स्युः। आत्मनेपदपक्षे प्रथमपुरुषे तु समानं स्यात्। शयिता शयितारौ शयितारः इति। परस्मैपदे वा आत्मनेपदे वा परस्मैपदस्य वा आत्मनेपदस्य वा स्थाने डारौ रसः भवत्येव। लुटः प्रथमस्य डारौ रसः इति उभयोरपि समानं भवति। तस्मात् लुटि प्रथमपुरुषे परस्मैपदात्मनेपदयोः रूपाणि समानानि स्युः। किन्तु मध्यमपुरुषादारभ्य तेषां भेदः स्यात्। लुटि लुड्विषये उच्यते, न तु अन्यत्र। अन्यत्र तु सर्वत्रापि भेदः स्यात्। तत्र शयितासे शयितासाथे शयिताध्वे शयिताहे शयितास्वहे शयितास्महे इति सूत्रं वर्तते उत्तमपुरुष एकवचने। तत्र सकारस्य स्थाने हकारादेशो भवेत्, शयिताहे इति। तत्सर्वं एध द्रष्टव्यम्। आत्मनेपदपक्षे शयिष्यते इति स्यात्। सरलम्। अतु शयतात् शयतां शयन्तु एवं रूपाणि स्युः। आत्मनेपदपक्षे शयतां शयेतां शयन्तां तत्र सरलम्। लोटि शप् प्रत्ययः सार्वधातुकगुणः एतत् सर्वम् अवधेयम्। विधिलिङ्ग् विधिलिङ्ग् किं भवेत्? अत् इति स्यात्। परस्मैपदपक्षे अश्रयत्, आत्मनेपदपक्षे अश्रयत। सरलम्। विधिलिङ्ग् परस्मैपदपक्षे शयेत्, आत्मनेपदपक्षे शयेत् शयेयातां शयेरन्, शयेत शयेयातां शयेरन् एवं स्यात्। विधिलिङ्ग् तत्र परस्मैपदपक्षे शयेत् शयेतां शयेयुः, शयेः शयेतं शयेत शयेयं शयेव शयेम एवं स्यात्। आत्मनेपदपक्षे शयेत शयेयातां शयेरन्, शयेथाः शयेयाथां शयेध्वं शयेय शयेवहि शयेमहि एवं स्यात्। आशीर्लिङ्ग् आशीर्लिङ्गि परस्मैपदे अकृत्सार्वधातुकयोर्दीर्घः इति इवर्णस्य दीर्घः स्यात्। शृञ्धातुः आशीर्लिङ्ग्। आशीर्लिङ्गः ति आदेशः, तिप् आदेशः। इतश्च इति इकारस्य लोपः, तकारः शिष्यते। यासुट् आगमः, श्री यास् अत्र सकारस्य लोपो भवेत्, लिङ्गस्य लोपोऽनन्त्यस्य इति। या यात्, श्री यात् इति स्यात्। अस्य कित्वात् आर्धधातुकं तत्र किदाशिषि इति सूत्रं वर्तते। आशिषि यदा यासुट् आगमः भवति तदा सः प्रत्ययः कित् भवति। तस्मादत्र गुणः न भवेत्।
किं भवेत्? अकृत् सार्वधातुकयोर् दीर्घः इति सूत्रं वर्तते। अकृत् सार्वधातुकयोर् दीर्घः किं लिखितं भवति? न, तत्र अकृत् सार्वधातुकयोर् अजन्ताङ्गस्य दीर्घः यादौ प्रत्यये न तु कृत् सार्वधातुकयोः। अत्र यादिः प्रत्ययः वर्तते, यकारादिः प्रत्ययः वर्तते। अयं यकारादिः प्रत्ययः कृत् प्रत्ययः न। इदं सार्वधातुकम् अपि न भवति। कथं सार्वधातुकं न भवति? आशिषि लिङ् आर्धधातुकं भवेत्। तस्मात् अकृत् सार्वधातुकयोः कृत् सार्वधातुक भिन्नः यकारादिः प्रत्ययः वर्तते। तस्मात् अजन्ताङ्गस्य दीर्घः स्यात्। श्रीयात् श्रीयात् श्रीयास्तां श्रीयासुः श्रीयाः श्रीयास्तं श्रीयास्त श्रीयासं श्रीयास्व श्रीयास्म इति स्यात्। आशीर्लिङ्गि आत्मनेपदपक्षे किं भवेत्? तो लिङ्गस्सीयुट् श्री सीय त सीयुट् आगमः। अत्र अस्य कित्वं नास्ति। आशिषि यासुट् कित् इत्यस्ति। किदाशिषि इति सूत्रं किं वर्तते? किदाशिषि इत्यत्र आशिषि किं कित् भवेत्? यासुट् कित् भवेत्। नाम यदा यासुट् आगमः भवति तदा सः प्रत्ययः कित् भवेत्। किन्तु अत्र कित्वं नास्ति। अत्र यासुट् आगमः नास्ति, तस्मात् अत्र कित्वं नास्ति। तस्मात् सार्वधातुकार्धधातुकयोः इति सार्वधातुकार्धधातुकयोः इति आर्धधातुकगुणः निर्बाधो भवति। तस्मात् पूर्वम् अत्र इडागमः अप्यस्ति। इट् शे इसीय त इति भवेत्। एचो यवायावः इति शय् इसीयत इति भवेत्। अत्र लोपो व्योर्वलि इति यकारस्य लोपः सकारस्य स्थाने अत्र सुट् तिथोः इत्यस्ति। सकार सुट् आगमः भवति। सुट् तिथोः इति सकारस्य आगमः। अस्य सकारस्य मूर्धन्यादेशः आदेशप्रत्ययोः इति अस्यापि सकारस्य मूर्धन्यादेशो भवेत्। परं ष्टुनाष्टुः इति टकारस्य टकारादेशो भवेत्। एवं शयिशीष्ट इति भवेत्। शयिशीष्ट शयिशीयास्तां शयिशीरन् शयिशीष्ठाः
शयिषीयास्थां शयिषीध्वं शयिषीध्वं तत्र मूर्धन्यादेशो भवेत् किम् तत्र विकल्पेन मूर्धन्यादेशो भवेत् शयिषीध्वं शयिषीढ्वम् इति तत्रापि तत्र किं वर्तते नाम यकारः वर्तते इन् ततः परः इड् वर्तते यकारः इणः परः इड् वर्तते तस्मात् विकल्पेन विभाषेटः इति विकल्पेन मूर्धन्यादेशो भवेत् शय् इट् एवं वर्तते तत्र अस्य सकारस्य स्थाने मूर्धन्यादेशः स्यात् शीध्वम् इति भवेत् इण् यकारः इण् तस्मात् इण् अन्तम् अङ्गं भवति तस्मात् परः इड् वर्तते तस्मात् विभाषेटः इति इणः परः यः इट् तस्मात् परः यः शीध्वं लुङ् लिट् अत्र शीध्वं वर्तते लुङ् लिट् नास्ति किन्तु शीध्वम् इति शब्द इति वर्णसमूहः वर्तते शीध्वं तस्मात् विभाषेटः इति अत्रापि विकल्पेन मूर्धन्यादेशः शयिषीध्वं शयिषीध्वम् इति रूपद्वयम् शयिषीय शयिषीवहि शयिषीमहि लुङ् तत्र किञ्चित् सूत्रं स्मर्तव्यम् अधुना लुङि निश्चिद्रुसृभ्यः कर्तरि चङ् इत्यस्ति पठतु सूत्रं पठतु निश्चिद्रुसृभ्यः श्रयादिभ्यश्च पठतु सम्यक् पठतु अहं पश्यामि किं लिखितं वर्तते इति श्र्यादिभ्यश्च न शयादिभ्यश्च श्र्या शय आदि नाम एवं भवति अत्र भवति यद्वदति तद् एवं वर्तते शयादि नाम अत्र शकारः रेफः अकारः किन्तु तथा न श्र्य शकारः रेफः यकारः श्र्यादि शयादि इति न केचन एवं उच्चरन्ति भ्वादिः इत्यस्ति कथं पठन्ति जनाः नैके जनाः भवादिः इति पठन्ति भवादिः इति पठन्ति तथा न पठनीयं भ्वादिः तथैव श्र्यादिः ण्यन्तात् पठतु ण्यन्तात् श्र्यादिभ्यश्च
श्रया श्रया श्रेयादिभ्यश्च कर्तृर्थे लुङि परे कर्तृर्थे ण्यन्तात् श्यादिभ्यश्च च्लेश्चङ् स्यात् कर्तृर्थे लुङि परे। नाम श्री द्रु सृ एते त्रयः धातवः निश्चिद्रुसृभ्यः। नी नाम ण्यन्तः धातुः, निजन्तः निङन्तः वा धातुः, निच्वा निङ्वा गृह्यते। श्यादयः नाम श्री द्रु सृ एते त्रयो धातवः। एतेभ्यः कर्तृर्थे लुङि परे नाम कर्तरि लुङि परे च्लेः चङ् स्यात्। सिचः अपवादोऽयम्। च्लेः सिच् न स्यात्, च्लेः चङ् स्यात्। तस्मात् श्री त इत्यस्ति। परस्मैपदपक्षः, परस्मैपदे ति इत्यादेशः, तत्र इकारस्य इतश्च इति लोपो भवेत्। परं च्लि च्लि प्रत्ययः च्लि लुङि इति। च्लेः सिच् इति प्राप्तं तस्य अपवादः निश्चिद्रुसृभ्यः कर्तरि चङ् इति। ण्यन्तात् श्यादिभ्यश्च च्लेः चङ् स्यात् कर्तृर्थे लुङि परे। श्री चङ् त अधुना किं भवेत्? चङि इति सूत्रं वर्तते। चङि द्वित्वं स्यात्। चङि चङि परे अनभ्यासस्य धात्ववयवस्य सर्वत्र सन्धिविश्लेषणं न करणीयम्। एकस्मिन्नेव पदे एकं पदं यदा पठति तदा सन्धेः विच्छेदः न करणीयः। संहितैकपदे नित्या इति नियमः वर्तते। अत्र एकपदं यदा एकपदं वर्तते समासः एकपदं भवति। धात्ववयवस्य, तत्र धातु अवयवस्य इति न वक्तव्यं। धात्ववयवस्य एकाचः द्वे द्वे स्तः द्वे स्तोजादेर्द्वितीयस्य द्वे स्तः अजादेः द्वितीयस्य इति। अत्र द्वित्वम् अभ्यासकार्याणि च क्रियन्ते चेत् श्री चङ् इत्यत्र चङ् इति अ नकारः इत् चकारश्च इत्। अत्र अकारस्य चङ् इत्यस्य ङित्वादत्र गुणो न भवेत्। अडागमः श्री गुणो न भवेत्, किन्तु इयङ् आदेशो भवेत्। अचिष्णुधातु भ्रुवां योर्यङ् वङौ इति अशिश्रियत् इति भवेत्।
अशिश्रियत अशिश्रियताम अशिश्रियन् अशिश्रियः अशिश्रियतम् अशिश्रियत अशिश्रियम् अशिश्रियाव अशिश्रियाम अन्यानि रूपाणि एवमेव आत्मनेपदेपि चङ् एव भवेत्। अशिश्रियत अशिश्रियेताम् अशिश्रियन्त अशिश्रियथाः अशिश्रियेताम् अशिश्रियध्वम् अशिश्रियध्वम् अशिश्रिये अशिश्रियावहि अशिश्रियामहि। तत्र अशिश्रियावहि अशिश्रियामहि इत्यत्र अतो दीर्घो यनीति दीर्घः स्यात्। यथा शपि लटि अपि लड् रूपेष्वपि दीर्घः क्रियते, तथैव अत्रापि अतो दीर्घो यनि इति दीर्घः भवेत्। अशिश्रियावहि अशिश्रियामहि इति। लृङ् अश्रयिष्यत् इति स्यात्। आत्मनेपदपक्षे अश्रयिष्यत सरलम्। अग्रिमः धातुः भृञ्जभरणे इति। भृञ्जभरणे धातोः स्वरः कः? अनुदात्तः। तस्मात् अस्य इट् निषेधो भवेत्। एका च उपदेशेन अनुदात्तादिति इट् निषेधः। तस्मात् अयं धातुः अनिट् भवेत्। निषेधः भवेत्। किन्तु लिटि किं भवेत्? लिटि लिटि इड् भवेद्वा न वा इति चेत् तत्र कृ सृ भृ वृ स्तु दृ सृ श्रुवो लिटि इत्यस्ति। तत्र भृ इति इत्यप्यस्ति। तस्मात् लिटि अपि अस्मात् इट् न भवेत्। सर्वत्रापि इट् न भवेत्। किन्तु अन्यत् किञ्चित् सूत्रमपि इड् विषये वर्तते। तत्र कृस्रभृवृ इति ऋद्धनोः स्ये इति सूत्रं वर्तते। ऋद्धनोः स्ये इति किं ऋतो अन्तेश्च स्यस्येत् स्यस्येत् अन्तेश्च स्यस्येत्। स्यस्येत् नाम किम्? स्यस्य इट् स्यस्य स्यस्य इट्। तस्मात् यदा पठामः तदा अवगत्य पठनीयम्। अनवगत्य पठ्यते चेत् बुद्धौ न किमप्यायाति। तस्मात् यदा पाठः समाप्यते तदा गृहं गत्वा वारं वारं सूत्रञ्च सूत्रस्य अर्थश्च सूत्रस्य वृत्तिः च वारं वारं बहुवारं बहुकृत्वः
पठ्यते मनसि कृत्वा पठ्यते चेत् अवगम्य पठ्यते चेदेव अनन्तरं कदाचित् पठितुं शक्यते। ऋतो हन्तेश्च स्यस्य इट्। ऋतो हन्तेश्च स्यस्य इट्। इट् वा इति नास्ति, विकल्पः नास्ति। स्यस्य इट् भवेत्। अयं धातुः ऋकारान्तः, तस्मात् अस्मात् परस्य स्य इति प्रत्ययस्य इट् भवेत्, अन्यत्र इट् न भवेत्। भृ परस्मैपदपक्षः लट् भृ शप् त न ति त इति न ति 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 भृ अति शप् गुणः ऋकारस्य गुणः अर्, अकारः गुणः किन्तु उरण्ड्रपरः इति रेफः अपि। भर् अति भरति भरति इति स्यात्। भरति आत्मनेपदपक्षे भरते इति स्यात्। भरति भरते। लिट् लकारः बभार बभ्रतुः बभ्रुः इति स्यात्। बभार बभ्रतुः बभ्रुः। भरति भरतः भरन्ति भरसि भरथः भरथ भरामि भरावः भरामः इति परस्मैपदपक्षे। आत्मनेपदपक्षे भरते भरेते भरन्ते भरसे भरेथे भरध्वे भरे भरावहे भरामहे। सरलं, सर्वेपि जानन्ति। लिट् लकारः भृ लिट्, लिटः स्थाने तिप्, तिपः स्थाने नल्, नल् इति अ किन्तु द्वित्वं भवेत्। भृ भृ अ। अत्र उरत् इति सूत्रं वर्तते। उरत् अभ्यासर्वर्णस्य अत्, तस्मात् परः रेफः अपि उरण्ड्रपरः इति। भृ अ हलादिशेषः इत्यस्ति, तस्मात् भ इति भवेत्। भ इति भवेत्। अभ्यासकार्यम् एवं प्रदर्श्यते मया। भ इति भवेत्। तस्मात् कुहोश्चुः न, कुहोश्चुः इति न, अन्यत् सूत्रं वर्तते। किम्? अभ्यासे चर्च। किं किं तस्य अर्थः पठतु। अभ्यासे चर्च इत्यस्ति। अभ्यासे जलां चरः जशश्च। अभ्यासे झलां चरः स्युः झषश्च। परं किं वर्तते? झषां झषः ख्यां चर इति विवेकः। झषां किं किं? ख्यां
खयाम खयां खयाम चरः खयां चर कुत्र वर्तते अभ्यासे चर्चा 83 अभ्यासे झलां चरः स्युः जशश्च जशां जशः खयां चर इति विवेकः विवेकः बभूव बभूव तन्नाम अभ्यासे किं भवेत् जशश्च अभ्यासे झलां चरः स्युः जशश्च इति सूत्रं तत्र झलाम् इत्यस्ति तत्र झलां स्थाने चर् जश् उभयोः आदेशः प्राप्तः किन्तु कुत्र कः आदेशो भवेदिति चेत् झषां जशः स्युः खयां चरः स्युः झषां जशः खयां चरः इति विवेकः झषां अत्र अभ्यासे झल् इत्यस्ति झल् इति यद्वर्तते तस्य स्थाने किं किं स्यात् जश् खयां स्थाने जश् चर् अभ्यासे चर् च इत्यस्ति झल् इत्यप्यनुवर्तते तत्र तस्मात् जश् चर् एवमस्ति तस्मात् कस्य स्थाने किं भवेदिति विवेकः क्रियते चेत् झश् एतेषां स्थाने जश् स्यात् जबगडदश् खफ छठत चटतौ एतस्मात् ऊर्ध्वं किं वर्तते ख वर्तते खय् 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 इत्यस्य स्थाने चर् खफ छठत चटतौ कपय् एतेषां स्थाने चर् एवम् आदेशो भवेत् अत्र किं भवति अत्र किं वर्तते झष् वर्तते भकारः वर्तते अभ्यासे तस्य स्थाने जश् आदेशो भवेत् एतत् स्मर्तव्यं झष् इत्यस्य स्थाने जश् खय् इत्यस्य स्थाने चर् झषां जश् खयां चर् अत्र भ इत्यस्य स्थाने जश् आदेशो भवेत् बकारः बभ्र अत्र किं भवेत् अस्य नित्वं भवति नल् इति नित् प्रत्ययो वर्तते अचो ञिणिति इति वृद्धिः आ उरन्रपरः अचो ञिणिति उरन्रपरः बभार बभार इति भवेत् द्विवचने ब इति समानं बभ्र अतुस् अत्र अतुस् इत्यस्य कित्वं भवति असंयोगात् लिट् कित् इति कित्वातिदेशो वर्तते तस्मात् अत्र गुणः न भवेत् आर्धधातुकगुणः न भवेत् वृद्धिस्तु नास्त्येव तस्मात् किम् अन्यत् किं भवेत् इको यणचि इक् वर्तते इवुर्ल इक् इकः अच् इको यणचि
इको यणचीति अस्य यण् रेफादेशो भवेत्। ऋवर्णस्य ऋकारस्य रेफो भवेत्। बभ्रतुः बभ्रतुः इति भवेत्। बभार बभ्रतुः। बहुवचनेपि उस् बभ्रुः तत्रापि यण्। मध्यमपुरुषे किं भवेत्? ब भृ थल् इट् नास्ति। क्राद्यन्यो लिटि सेट् भवेदिति क्रादिनियमात् अनिट् भवति। तस्मात् अत्र इडागमः नास्ति, किन्तु थल् इत्यस्य पित्वं वर्तते। थल् इति सिप् इत्यस्य स्थाने थल् आदेशः अभूत्। तस्मात् थल् इत्यस्य पित्वं स्थानिवनादेशो अनन्वितौ इति थल् इत्यस्य पित्वं वर्तते। तस्मात् असंयोगा लिट् इति अस्य कित्वं नास्ति। थल् इति अकित् आर्धधातुकम्। तस्मात् सार्वधातुकार्धधातुकयोः इति गुणः अत्र वृद्धिः न स्यात्, नित्वं नास्ति। थल् इत्यस्य नित्वं नास्ति, तस्मात् गुणः न वृद्धिः न भवेत्, किन्तु गुणः भवेत्। सार्वधातुकार्धधातुकयोः इति आर्धधातुकगुणः। बभर्थ बभर्थ वदतु। बभर्थ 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 इट्स नॉट महाप्राणः सम्यक् न आयाति। बभर्थ ब ब भ ब भर्थ। Once again, ta became alpa prana. Babhartha. Tha. Yeah. Okay. Yeah. Babhartha. Babhrathuhu. Babhra. बभ्रथुः बभ्र इति भवेत्। मध्यमपुरुष बहुवचने तत्र गुणवृद्धि न भवतः यण् एव भवेत्, बभ्र इति भवेत्। बभार बभर इति उत्तमपुरुषैकवचने विकल्पः स्यात्, निद्विकल्पात् विकल्पः स्यात्। नित्वपक्षे वृद्धिः, नित्वाभावपक्षे गुणः स्यात्। तस्मात् बभार बभर, नित्वपक्षे बभार, नित्व अभावपक्षे बभर इति स्यात्। द्विवचने बभ्रव बभ्रव बभ्रम बभ्रव बभ्रम। अगेन बभ्रम। तत्र बभ्रम इति न वक्तव्यम्।
बभ्रम इति न वक्तव्यं, बभ्रम। तत् किमर्थम् इति चेत् कदाचित् नैके जनाः अत्रापि दोषं कुर्वन्ति। यथा उच्चारणे यदा ऋ वर्तते तदा अनचिचा इति द्वित्वं न भवेत्। प्रकृतिः इत्यस्ति, केचन प्रकृतिः इति वदन्ति, किन्तु अत्र अच् वर्तते, पकाराद् ऊर्ध्वं रेफः वर्तते, अकारः, अत्र ककारः ऋवर्णः वर्तते। अत्र द्वित्वं, ककारस्य द्वित्वं न भवेत्। अनचिचा इति अस्य द्वित्वं न भवेत्। प्रक्रमः इति यदि वर्तते, प्रक्रमः, प्रक्रिया, अत्र द्वित्वं स्यात्। अनचिचा इति अत्र द्वित्वं स्यात्। प्रक्रिया, अत्र द्वित्वं भवितुम् अर्हति। तस्मात् प्रक्रिया इति द्वित्वयुक्तम् उच्चारणम् अत्र सम्यक्, साधु। किन्तु अत्र प्रकृतिः अत्र द्वित्वयुक्तम् उच्चारणम् असाधु। यदा रेफः वर्तते तत्र अनचिचा, तत्र अच् नास्ति, अच् परकः यर् नास्ति। यरोद्वेवास्तः न तु अचि इति सूत्रम्। अचः परस्य यरोद्वेवास्तः न तु अचि इति अनचिचा इत्यस्य अर्थः। किन्तु नैके जनाः अत्रापि प्रकृतिः इति वदन्ति। बभार, बभ्रव, बभ्रम, बभ्रव इति न वक्तव्यं, बभ्रव। आत्मनेपदपक्षे बभ्रे इति स्यात्। तत्र भृ, बभृ, ए लिटस्तझयोरेशिरेचिति ए इति वर्तते। अस्य कित्वात् गुणवृद्धिः न भवतः यण् भवेत्, बभ्रे इति भवेत्। अत्र तु द्वित्वं सम्यक्, बभ्रे एवं भवेत्, ब एवं स्यात्, उच्चारणसमये एवं स्यात् प्रायः। तत्र अनचिचा इति द्वित्वं, तत्र झलां जश् झषि इति वर्तते, झलां जश् झषि इति तत्र एवं भवेत्। अनचिचा, अनचिचा सर्वत्रापि भवति इदं, किन्तु अस्माभिः प्रायः तन्न स्मर्यते। अनचिचा इति ब, भ, भ, र, ए एवं भवेत्। अस्य प्रथमस्य भकारस्य झलां जशोन्ते इति, न झलां जश् झषि इति, झलां जश् झषि इति प्रथमस्य भकारस्य बकारादेशो भवेत्। बभ्रे, तस्मात् उच्चारणसमये बभ्रे इति भवेत्, बभ्रे इति। बभ्रे इत्यपि साधु, अस्य विकल्पः वर्तते, अनचिचा इत्यस्य विकल्पः वर्तते चेत् बभ्रे इत्यपि साधु, बभ्रे। किन्तु प्रायः अस्माभिः बभ्रे इत्येव उच्चार्यते। सूक्ष्मतया दृश्यते चेत् एतत् सर्वम् अवगन्तुं शक्यते, कः कथम् उच्चारणं करोति इति।
बभ्रे बभ्राते बभ्रिरे बभृशे बभृशे इति न बभृशे तत्र ऋ एव तिष्ठति अत्र बभृशे से इत्यस्ति बभृसे आदेशप्रत्ययोः इति सकारस्य स्थाने मूर्धन्यादेशो भवेत् बभृशे अत्रापि बभृशे इति न वक्तव्यं बभृशे बभ्राथे बभृड्वे इति स्यात् तत्र इणश्शु शीध्वं लुङ्लिटां धोङ्गात् इति तत्र विकल्पः नास्ति इणशीध्वं लुङ्लिटां धोङ्गात् इति मूर्धन्यादेशः भवेदेव तत्र बभृड्वे इति स्यात् एवं खलु बभृशे बभृड्वे इति क्षणं बभृड्वे इत्येव स्यात् बभ्रे बभृवहे बभृमहे बभ्रे बभृवहे बभृमहे एवं आत्मनेपदपक्षे लिटि एवं रूपाणि स्युः नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तु कामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्